दर्शनं देवदेवस्य दर्शनं पापनाशनम् दर्शनं स्वर्गसोपानं दर्शनं मोक्षसाधनम् दर्शनप्रियाः स्वयं च सुदर्शनाः अयि वार्तावली वीक्षकाः महावीरप्रतिपादितं दर्शनतत्त्वसारं स्मारं स्मारं भवतां समेषां समक्षं पुनरपि स नमः समुपस्थितः अहमेष नारायणदत्तः। देवस्य जिनेन्द्रस्य दर्शनमाहात्म्ये मुग्धमानसाः सम्यक् दर्शनपरं तत्त्वं परिपालयन्तः च प्रियाः दर्शकाः जैन सिद्धान्तख्यापकेन विशिष्टाङ्केन सह स नारायणदत्तः च अहम् एषः गवीशद्विवेदी अपि नौमि सर्वान्। सम्यक् गवीश, अधुना यथाक्रमं वार्तावल्याः आद्यं सुभाषिताख्यं प्रभागं प्रस्तोतुमस्ति कालः समुपस्थितः। सत्यं, तर्हि अविलम्बं सनातनं जैनमतवैशिष्ट्यप्रतिपादकं च व्रतपञ्चकमाहात्म्यख्यापकं सुभाषितम् आदौ कर्णगोचरीकुर्मः। अस्तेयं ब्रह्मचर्यं च अलोभस्त्याग एव च व्रतानि पञ्च भिक्षूणामहिंसा परमात्मेह। योगी के लिए 5 व्रत बताए गए हैं: अस्तेय, ब्रह्मचर्य, अलोभ, त्याग तथा अहिंसा। इन 5 व्रतों में अहिंसा सबसे बड़ा व्रत है। The essence of spiritual advancement lies in upholding integrity, celibacy, non-covetousness, renunciation, as well as non-violence, with non-violence being the ultimate attribute. साधु ईदृशं सुष्ठु सम्यग् वा भाषितं नूनं सम्यक् श्रवणप्रियत्वमपि कामयते इत्येतं विचारं मन्ये सर्वे अङ्गीकुर्युः। सत्यम्, एतदर्थमेव कल्पिताः सन्ति संक्षिप्तीकृताः साप्ताहिक्यः प्रवाहि वार्ताः एताः। सत्यपि प्रबले निदाघे लोकसभा निर्वाचनस्य प्रथमचरणगतं मतदानं सम्यग् रूपेण प्रायः शान्तिपूर्णरीत्या च जातम्। ध्यातव्यमेतद् यत् 17 राज्यानाम् अथ 4 केन्द्रशासितप्रदेशानां 2,100 निर्वाचनक्षेत्रेषु एतस्मिन् क्रमे मतदानम् अभवत्, यत्र सपाद 1600 प्रत्याशिनां भाग्यनिर्धारणं मतदानाङ्कनयन्त्रे पिहितम्। तावत् लोकतन्त्रस्य महापर्वणि मतदानार्थं जनेषु अत्यन्तम् उत्साहः दृष्टिङ्गतः। लोकसभा निर्वाचन सम्बद्धे प्रथमचरणे पश्चिमबंगाल राज्यस्य लोकसभासनत्रये अपि मतदानम् अनुष्ठितम् अभवत्। तावत् कूचबिहार लोकसभा निर्वाचन क्षेत्रे हिंसायाः घटनाः दृष्टाः। तत्रत्यः मतदातृवर्गः मतदानकेन्द्राणि यावदेव न गन्तुं शक्नुयात् तदर्थं तृणमूल कांग्रेस् इत्येतस्य दलस्य कार्यकर्तृभिः बहुत्र प्रस्तरक्षेपः एव विहितः। गुजरातस्य लोकसभा निर्वाचनार्थं तत्रत्येषु सर्वेषु 26 आसनेषु मतदानं तृतीयचरणे अनुष्ठितं स्यात्। तावत् केन्द्रीयः गृहमन्त्री अमितशाहः गुजरातस्य गान्धीनगरासनात् लोकसभा निर्वाचनार्थं स्वनामाङ्कनं प्रपूर्य उक्तवान् यत् स्वाभिमानपरं तथ्यं हि एतत् यत् एतस्य हि गान्धीनगरासनस्य एव प्रतिनिधित्वं लालकृष्णः आडवाणीः अटल बिहारी वाजपेयी कृतवन्तौ। एतस्य एव च आसनस्य मतदातृत्वं भजते प्रधानमन्त्री नरेन्द्र मोदी इति। कांग्रेस दलस्य नेता राहुल गांधी लोकसभा निर्वाचनम् आलक्ष्य केरल राज्यस्य कन्नूर नगरे जनसभा सम्बोधनक्रमे भाजपा दलम् आक्षिप्तवान्। असौ उक्तवान् यत् भाजपा इत्येतत् दलं भारतीयेषु बलपूर्वकम् एकं राष्ट्रम् एकः इतिहासः एका च भाषा इति भावम् आरोपयितुम् इच्छति। तत्रैव कांग्रेस दलम् अथ च संयुक्त प्रगतिशील संयुतिः देशस्य विविधतायां विश्वसितः इति। पैलेस्टाइन इत्येतस्मै देशाय संयुक्तराष्ट्रस्य पूर्णसदस्यता नैव प्रदत्तं। संयुक्तराज्यामेरिकादेशेन एतं देशं विरुध्य संयुक्तराष्ट्रियसुरक्षापरिषदि वीटो इत्याख्यः विशेषाधिकारः प्रयुक्तः। रामनवमी पर्वावसरे अयोध्यायाः राममन्दिरे भगवतः श्रीरामस्य विग्रहे द्विप्रहरे 12 परं 5 निमेषावधिकः सूर्यतिलकः अद्भुतरीत्या जातः। एतद् दृश्यं वीक्ष्य देशवासिभिः सह प्रधानमन्त्री नरेन्द्र मोदी अपि भावविह्वलः दृष्टः। तावत् भगवतः श्रीरामस्य बालविग्रहे नाम तदीये शिरसि सूर्यकिरणाः यदा मध्याह्ने साक्षादापतिताः तदा समग्रं दृश्यं तत्रत्यम् अलौकिकं दिव्यं च अजायत। मन धारण भव भयदा
जिन्होंने यूज किया है वो जानते हैं असली हींग का स्वाद। MDH सुपर हींग, शुद्धता का असली तड़का। शुक्ला बता रहा था आपके बाबूजी ने जायदाद का कुछ हिस्सा नौकर के नाम कर दिया। अब नौकर हर काम अपना घर समझ के करेगा। समरकूल, जो हर दिल करे कबूल। लाखों की संख्या में श्रद्धालु पहुँचे अयोध्या। बरसों की प्रतीक्षा के बाद हमारे अयोध्या का गौरव लौटा है। नहीं तो पहले टेंट, टूटे घाट, गंदगी, कोई फैसिलिटी नहीं। और अब काशी देखो, केदारनाथ देखो, उज्जैन देखो, सोमनाथ देखो, सब भव्य दिव्य। और मोदी जी कहते हैं ये तो बस ट्रेलर है, आस्था का परचम लहराता रहे। ये है मोदी की गारंटी, इसलिए हमारा पहला वोट मोदी को। ये है हमारी भी गारंटी। कमल का बटन दबाएं, भाजपा को जिताएं। जीरा से प्यास बुझाएं, डाइजेशन के लिए मस्त, शरीर में नमक पानी का बैलेंस बनाए। शुक्ला बता रहा था आपके बाबूजी ने जायदाद का कुछ हिस्सा नौकर के नाम कर दिया। अब नौकर हर काम अपना घर समझ के करेगा। समरकूल, जो हर दिल करे कबूल। वेट। हाँ ले फोटो, अपनी ही है, अपने ने ही बनाई और अपने ही वोटों से बनी है वंदे भारत। हाँ यार, किसने सोचा था हमारी ट्रेनों में रिवॉल्विंग सीट्स, विस्टा डोम्स होंगे। एयरपोर्ट जैसे एस्केलेटर्स, लाउंजेस, फूड कोर्ट रेलवे स्टेशन पर होंगे। शहर शहर मेट्रो और अब तो बुलेट ट्रेन भी आ रही है। और फिर भी पता है मोदी जी क्या कहते हैं कि ये तो बस ट्रेलर है। लाइफ इजी बना दी मोदी जी ने। और अब हम उनकी जीत इजी बनाएंगे। वर्ल्ड क्लास फैसिलिटीज की गारंटी मोदी की, मोदी जी को वोट देने की गारंटी हमारी। कमल का बटन दबाएं, भाजपा को जिताएं। दर्शकाः, प्रवाहिवार्तानां प्रस्तुतेः पश्चात् तावत् सम्प्रति क्रमः आगतः अस्ति प्रतिवेदनविशेषप्रस्तुतेः। यथाक्रमम् उचितमेव स्मारितं भवता। दर्शकाः, अद्य विशेषप्रतिवेदने महावीरं तत्सारिताञ्च जैनसिद्धान्तान् तदीय वैशिष्ट्येन सह प्रस्तोतुं कालः एषः। उक्तमपि दर्शनं जिनसूर्यस्य संसारध्वान्तनाशनम्। अथ बोधनं चित्तपद्मस्य समस्तार्थप्रकाशनम्। तर्हि जिनसूर्यस्य दर्शनं चित्तपद्मस्य समस्तार्थप्रकाशनं च सम्यक् ज्ञानपुरस्सरं यथा यथं प्रस्तोतुं प्रयत्यते एतेन प्रतिवेदनमाध्यमेन। जैन विचारधारा भारतीय परंपरायाः महत्वपूर्णाङ्गत्वेन अस्ति। अहिंसा, सत्या, परिग्रहाः जैनमतस्य प्रमुखोद्देश्याः सन्ति। जैनजनश्रुत्यनुसारं 24 तीर्थङ्करेति विशेषोपाधिभूषिताः जैनमतस्य प्रचारं कृतवन्तः। तेषु वर्धमान महावीरः जैनमतावलम्बिनाम् अन्तिमः तीर्थङ्करः आसीत्। तत्कालीन समाजे जैनमतस्य सर्वाधिक प्रचारानुसरणकारणेन आचार्य महावीरः एव जैनमतस्य प्रवर्तकत्वेन मन्यते। वस्तुतः जैनमते दिगंबर श्वेतांबर इति समुदायद्वयमस्ति। उभयोः एतयोः मध्ये भिन्नता तु अल्पैव, मूलसिद्धान्ताः परं समानाः एव। जैनमतस्य मूलमन्त्रः अहिंसा परमो धर्मः इति, अर्थात् अहिंसा एव सर्वोच्च धर्मः विद्यते। जैनमतं जीवने दयानुशासन हिंसानां परिपालनं सदैव शिक्षयति। जैनमतेन समाजे एकतायाः सन्देशः प्रकाशितः। प्राणिमात्रं प्रति सहानुभूतेः, सम्मानस्य च शिक्षा तेन प्रसारिता। जैनमतानुसारं स्वाध्याय तपोध्यानैः आत्मनः शुद्धिः भवति। जैनमतस्य महत्वपूर्ण सिद्धान्तेषु अनेकान्तवादः, त्रिरत्नं, पंचमहाव्रतानि, निर्वाणमार्गः च विशेषत्वेन सन्ति। तेषु महत्वपूर्ण सिद्धान्तेषु त्रिरत्नम् अर्थात् सम्यक् ज्ञानं, सम्यक् दर्शनं, सम्यक् कर्म च प्रमुखत्वेन सन्ति। सम्यक् ज्ञानस्य तात्पर्यं जैनमतस्य मुक्तिविषये सम्पूर्णं सत्यज्ञानम् इति भवति। सम्यक् दर्शनम् अर्थात् तीर्थङ्करेषु पूर्ण विश्वासः। सम्यक् कर्म अर्थात्
तीर्थंकर इव व्यवहारः आचरणम् इति। त्रिरत्न परिपालकः मनुष्यः कर्म बन्धनादिभ्यः मुक्तिं प्राप्य मोक्षत्वमनुगच्छति। जैन मतानुयायिनः पञ्चमहाव्रतानां पालनं कुर्वन्ति। एतानि पञ्चमहाव्रतानि सन्ति अहिंसा, सत्यम्, अस्तेयः, ब्रह्मचर्यम्, अपरिग्रहः इति। भारतस्य जैन मन्दिराणि तीर्थस्थलानि भक्तेभ्यः महत्वपूर्णानि सन्ति। अथ अत्र जैन समुदायस्य जनाः नियमितरूपेण तत्र आराध्य पूजनार्थं यात्रायै यान्ति। वस्तुतः जैनमतम् एकं सन्तुलितं सामर्थ्यपूर्ण जीवनं जीवितुं मार्गं प्रशस्तीकरोति। वार्तावली वृत्तं डीडी न्यूज़। आधे बाउल दही में 4 चम्मच MDH चटनी पुदीना मसाला डाला, स्टर करो, पुदीना चटनी तैयार। MDH चटनी पुदीना मसाला। तब घर में अगर कोई बीमार पड़ जाए ना तो इलाज के लिए घर बिक जाता था, पीढ़ियां कर्ज में डूब जाती थी। और आज तो अस्पताल के खर्चे की फिक्र नहीं सताती। और याद है जब 60 साल में सिर्फ 7 एम्स बने थे, वहीं 10 साल में 16 नए बन गए। और फिर भी मोदी जी कहते हैं ये तो बस ट्रेलर है। करोड़ों लोगों को 5 लाख तक का मुफ्त इलाज मिला है। ये है मोदी की गारंटी। तो फिर हमने भी सोच लिया, फिर एक बार मोदी सरकार। और ये है हमारी भी गारंटी। कमल का बटन दबाएं, भाजपा को जिताएं। आज दही बड़ा खाने का मन है। वाह क्या स्वाद! असली स्वाद तो MDH दही बड़ा रायता मसाले से ही आता है। आज हमारी किसान सम्मान निधि सीधे हमारे बैंक खाते में आती है। अब हमारा हक कोई नहीं मार सकता। नहीं तो पहले फसल बिचौलिए कौड़ियों के भाव ले जाते थे, लेकिन अब बीज से बाजार तक साथ खड़े हैं मोदी जी। बड़ा फसल बीमा, किसान क्रेडिट कार्ड, सॉइल हेल्थ कार्ड, सबसे ज्यादा फसलों पर MSP, हर खेत को पानी, नैनो यूरिया, अब ड्रोन की भी तैयारी। लेकिन फिर भी मोदी जी कहते हैं ये तो बस ट्रेलर है। किसान कल्याण की गारंटी मोदी जी की, और उन्हें जिताना ये है हमारी भी गारंटी। कमल का बटन दबाएं, भाजपा को जिताएं। सम्यक् जैन सिद्धांत समुपस्थापकं प्रतिवेदनम् एतत्। स्मरामि श्लोकं च एकमहम् अधुना यथा प्रसंगम। दर्शनं जिनचन्द्रस्य सद्धर्मामृतवर्षणं जन्मदाह विनाशाय वर्धनं सुखवारिधेः। जीवादितत्व प्रतिपादकाय सम्यक्त्व मुख्याष्टगुणाश्रयाय प्रशांत रूपाय दिगंबराय मूलस्वरूपाय नमो जिनाय। दर्शकाः, श्लोकेन एतेन सह भवन्तः अवगतवन्तः एव भवेयुः यत् अद्यतनः साक्षात्कार प्रभागः जैन सिद्धांत संसारेण एव सम्बद्धः स्यात् इति। सत्यम्। अद्य संवाद सरण्यां क्रमः अस्ति जैन सिद्धान्तानां विशेषतः विश्लेषणस्य। तदर्थं साधित संपर्कः अस्ति अस्माभिः। सम्यक् चरित्रस्य समीक्षा बुद्ध्या सह श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य जैन दर्शन विभागीयः प्रोफेसर अनेकांत कुमार जैनवर्यः। नमस्कारः महोदय, वार्तावली कार्यक्रमे भवतः हार्दिकं स्वागतं करोमि। धन्यवाद। महोदय, सर्वादौ प्रष्टुमिच्छामि यत् भवान् 23 वर्षेभ्यः जैन दर्शनस्य अध्ययन अध्यापने संलग्नः अस्ति। तावत् जैन दर्शनस्य अध्ययनाध्यापनपरा एषा ज्ञानयात्रा भवतः कथं समारब्धा? परंपरातः जैन दर्शनं प्राप्तं। मम पितुः आचार्य फूलचंद्र जैन प्रेमी महाभागाः संपूर्णानंद संस्कृत विश्वविद्यालये जैन दर्शन विभागस्य अध्यक्षः अभवत्। सम्प्रति निवृत्तः। मम माता अपि जैन दर्शनस्य विदुषी अस्ति। सापि विश्वविद्यालये अध्यापति स्म।
काश्यां बहवः जैन विद्वांसः आसन्, यथा पंडित कैलाश चंद्र शास्त्रिणः, पंडित फूलचंद शास्त्रिणः इत्यादयः। एतेषां सर्वेषां महान् विदुषः सः बाल्यकालात् एव मम संगति आसीत्। मम प्रारंभिक अध्ययनं काशीनगरे अभवत्, तदनन्तरं राजस्थाने उच्चशिक्षां प्राप्तवान्। अस्तु महोदय, तावत् मम अग्रिमः प्रश्नः अस्ति यत् जैनदर्शनम् अहिंसात्मकदर्शनत्वेन प्रसिद्धमस्ति। वास्तविकं तथ्यम् एतदस्ति यत् सामान्यजीवने वास्तविकजीवने कथञ्चित् जीवहत्या तु भवत्येव। एतस्मिन् विषये जनमानसः अतीव दुविधाम् अनुभवति। एतस्मिन् विषये भवान् किं कथयति? जैन दर्शने यावत् अहिंसा विस्तृत सूक्ष्म गहन रूपेण विवेचिता, तावत् व्यवहारिक रूपत्वम् अपि प्रदत्तम्। अतः सर्वप्रथमं हिंसायाः स्वरूपं प्रकटीकृतं चत्वारसूत्रे आचार्य उमास्वामी महोदय लिखितं प्रमत्त योगात् प्राण व्यपरोपणम हिंसा, अर्थात प्रमाद योग परिणति सद्भावात् कस्यापि जीवस्य घातो बधो वा हिंसा, तथा च हिंसा परित्याग एव अहिंसा भवति। क्रोध मान माया लोभादि कषायुक्तः रागादि भाव सहितश्च परिणामः प्रमादः इति। एतैः प्रमादैः सह मनोवचन कायानां काभिः प्रवृत्तिभिः क्रियाभिर्वा स्वस्य परस्य वा द्रव्य प्राणान् भाव प्राणान् वा घातनं पीडनं वा हिंसा भवति। तद विरतिः इति अहिंसा। आचार्य अमृतचंद्र महोदय पुरुषार्थ सिद्धिउपाय ग्रंथे अहिंसाया बहु सूक्ष्म चिंतनं ते कृतवन्तः। ते उक्तवन्तः अप्रादुर्भावा खलु रागादीनां भवत्य हिंसेति, तेषां देवोत्पत्तिर्हिंसेति जिनागमस्य संक्षेपः। अर्थात आत्मनि रागद्वेष भावा यदा आविर्भवन्ति तदा हिंसा भवति। यदि आत्मनि रागद्वेष भावा न सन्ति तदा हिंसा न भवति इति आध्यात्मिक सूक्ष्म व्याख्या तेषाम् उक्तवन्तः। अहम् एकं दृष्टान्तं श्रावयामि। एकदा प्रधान शिष्यः आसीत् गौतमः महावीरस्य। एकदा प्रधान शिष्यः सः गौतमः भगवतो महावीरम् अपृच्छत्, भो कथं गमनं, कथम् उपदिष्टं, कथं निद्रां, कथं खादितव्यं, यथा पापेन न बध्यते। स प्राकृत भाषायाम् उक्तं, कथं चिरे, कथं चिट्ठे, कथम आसे, कथं सये, कथं बुज्झेज्य भासेज्य, कथं पावं न बज्झे। तदा ते उक्तवन्तः, अस्मिन् अस्ति समाधानं। ते उक्तवन्तः, यतनेन गमनं, यतनेन उपविष्टं, यतनेन निद्रां, यतनेन खादितव्यम्, एवं पापेन न बाध्यते। जदं चिरे, जदं चिट्ठे, जदमासे, जदं सये, जयं भुज्येज्य भासेज्य, एवं पावं न बध्यते। बहु उदार भावना अहिंसा विषये भगवतो महावीरः उक्तवन्तः। ते सर्वेषु मैत्रीषु सर्वेषु मैत्रीं गुणिषु प्रमोदम् इति उक्तम्। अक्लिष्टेषु जीवेषु कृपाप्रत्वं माध्यस्थ भावं विपरीत वृत्तौ तदा ममात्मा विदधातु देवः। बहवः प्रयोग रूपेण तत्र हिंसा अहिंसाया अहिंसा एक व्रतमस्ति। ये साधवः सन्ति ते अहिंसा महाव्रतानां पालनं कुर्वन्ति, किन्तु ये गृहस्थाः सन्ति अस्माकं सदृशं ते अणुव्रत रूपेण पालयन्ति। संपूर्ण अहिंसा व्रतं ते पालितुं न शक्नुवन्ति इति ते वदन्ति। अतः ते चत्वारः विभागाः हिंसायाः कृतवन्तः। अत्र विशेषतव्य ध्यातव्य भवान्, प्रत्येकस्य श्रावकस्य कर्तव्य अस्ति यत् तेन एतादृशी आजीविका स्वीकर्तव्या येन हिंसा लोकनिंदा धर्म विरोधो न। अतएव भगवतो महावीरः व्यवहारिक अहिंसा सिद्धांत नाय कल्याणाय ते दत्तवन्तः। अस्तु महोदय, ध्यान योग विषये वयं सर्वे एव जानीमः। जैन धर्मे तत्र जैन योगः, जैन ध्यानम्, आतति प्रबन्धनादिकं किं विशिष्टं तत्र खलु भवति? एतत् सर्वं कथं क्रियते? अथ जैन योग ध्यान आतति प्रबन्धनादिभिः कथं लाभः भवितुं शक्नोति? जैन परंपरायाम् आदिकालतः योग परंपरा विद्यते। एतत् महत्वपूर्णं प्रमाणम् इममस्ति कि पुरातात्विक प्रमाणानि ये उपलभ्यन्ते
तत्र सर्वासु या मूर्तयः जैनपरम्परायां मिलति स खड्गासनरूपेण मिलति या पद्मासनरूपेण मिलति, अन्य कोऽपि आसनं ते न स्वीकुर्वन्ति। अतः ध्यानयोगस्य परम्परा जैनपरम्परायां प्राचीनकालादेव जैनाचार्याः लिखितवन्तः योगविषयोपरि। तत्र आदामे संवरो योगो इति अस्ति योगस्य लक्षणं। योगश्चित्तवृत्तिनिरोधः इति पतंजलि योगेन प्रतिपादितम्। अत्रापि आदामे संवरो योगो और ध्यानस्य अपि लक्षणं जैन परंपरायाम् अस्ति। चत्वारसूत्र ग्रंथे द्रव्य संग्रह ग्रंथे अस्ति, तथा बहूनि शास्त्राणि लिखितवन्तः आचार्यैः योग परंपरायां योग विषयोपरि। भवता भारत प्रशासन पक्षतः आयोजितेषु सम्मेलनेषु तत्र जैन दर्शनस्य जैन विचारधारायाः प्रतिनिधित्वं समाचरितमस्ति। तत्र ज्ञातुम् इच्छामि यत् विदेशेषु निवसतां जनानां मनसि जैन विचारधारायाः कथं प्रभावः प्रतिक्रिया वा दृश्यते। जैन परंपरा विदेशेषुपि विद्यन्ते। तत्र 50-शताधिकं विश्वविद्यालयेषु विशिष्टरूपेण जैन विभागः, जैन दर्शन विभागः, तत्र जैन अध्ययन केन्द्रं प्रचलन्ति। तथा बहवः विद्यार्थिनः तत्र पठन्ति, तथा च बहवः अध्यापकाः तत्र पाठयन्ति। अनुसन्धानकार्यं, पाण्डुलिपि सम्पादन कार्यं तत्र चलन्ति। तर्हि तत्र कथं प्रतिक्रियां पश्यति जनानां। विदेशेषुपि ये वैदेशिकाः सन्ति ते बहु रुचिपूर्वकं ते शृण्वन्ति कीदृशः जैनदर्शनस्य अनेकान्तवादः अस्ति, स्याद्वादः अस्ति, अहिंसा सिद्धान्तः अस्ति। तथा च शाकाहारस्य बहु प्रभावः तत्र बहवः विदेशेषु छात्रेषु तथा विश्वविद्यालयेषु शाकाहारस्य, भगवत् महावीरस्य शाकाहारस्य बहु प्रभावः तत्र वर्तते। मांसभक्षणं तु अस्माकं परंपरा नास्ति। अस्माकं भारतीय परंपरायामपि मूलभूत परंपरा शाकाहार परंपरा अस्ति। तथा पर जीव घातनम् इति पापं सर्वत्र इति प्रतिपादितम्। अस्तु महोदय, मम अन्तिमः प्रश्नः महावीर जयन्ती सम्बद्धः अस्ति। तत्र वयं महावीर जन्म कल्याण उत्सवायोजनस्य किं माहात्म्यम् इति ज्ञातुम् इच्छामि। ततः अनन्तरं च जैन दर्शनस्य सः कः सन्देशः भविष्यति यः भवान् युवभ्यः अत्र प्रदातुम् इच्छति। बहु सम्यक्। इदानीम् 21 दिनाङ्के अप्रैल मासे भगवतो महावीर जन्म कल्याण महोत्सवः भविष्यति। तथा च इदानीं निर्वाणस्य 5,000,500 इति निर्वाण महोत्सव वर्षः अपि इदानीं प्रचलति। युवभ्यः भगवतो महावीरो सप्तव्यसनानां त्यागस्य उपदेशो दत्तवन्तः। द्यूतमांस सुरावेश्या खेट चौर्य परांगनाः महापापानि सप्तेति व्यसनानि त्यजेत् बुधः। किमस्ति एते सप्त व्यसनानि सन्ति। तो जीवने एतद् बहु विनाशकारकः। प्रथममस्ति द्यूतक्रीडा। वर्तमान आधुनिक युगे इंटरनेट माध्यमेन युवानः बैटिंग इत्यादि द्यूतं क्रीडन्ति। ते सर्वधनं नाशयन्ति। अन्यमस्ति मांसभक्षणं। मांसभक्षणम् अपि एकं व्यसनम् इति भगवतो महावीर प्रतिपादितम्। मांसभक्षणे मनसि सदैव हिंसा भावना चलति, अतएव मानसिक दुःखं भवति। अन्यमस्ति तृतीयं सुरापानं, तस्य त्यागः अपि आवश्यकः। चतुर्थम् अस्ति वेश्यागमनं, बहु पापकारकम् अस्ति इयं। तथा च परिवारनाशकम् अपि अस्ति, अतः वेश्यागमनम् अपि व्यसनम् अस्ति। पंचमस्ति आखेटम्। आधुनिक युगे वर्चुअल गेमिंग माध्यमेन अपि आखेट क्रीडा भवति। अत्यंत भावहिंसा पापं च ते बन्धयन्ति। अन्यमस्ति चौर्यकर्मः। भ्रष्टाचारस्य मूलमस्ति चौर्यकर्म। अन्यमस्ति सप्तमस्ति पर स्त्री सेवनम्। आधुनिक युगे विवाहेतर संबंधः बहु प्रचलिताः। बहु विशाला समस्या अस्ति इदानीं। परिवारस्य सुखस्य नाशः भवति, अशान्ति भवति।
अतएव भगवतो महावीराः युवभ्यः सुखजीवनाय सप्तव्यसनानां त्यागस्य उपदेशो दत्तवन्तः। तर्हि सप्तव्यसनानाम् अस्माकं दर्शकाः अवश्यमेव अनुपालनं करिष्यन्ति। वार्तावली कार्यक्रमाय भवता समयः प्रदत्तः, समयः कल्पितः। जैन दर्शनस्य विषये भवता अत्र सविस्तरं अस्माकं दर्शकानां कृते ज्ञापितः। तदर्थं भवते भूरिशः धन्यवादाः। नमस्कारः। धन्यवाद। शोभनं सम्यक् दर्शनं सम्यक् ज्ञानं सम्यक् चरित्रं तु यथाक्रमं सुसम्पन्नम्। अधुना कः क्रमः शिष्टः? क्रमः एकः विशेषः अस्ति सम्प्रति अवशिष्टः गविश। स च क्रमः सश्रवणं सदर्शनं सनृत्यं च सङ्गीतेन सह अन्वेति। सत्यमुक्तं भवता। दर्शकाः आयान्तु सङ्गीतनिर्झरी क्रमे अद्यतने किमस्ति नवीनम् इति साक्षात् कुर्मः। अजेय देव जैन जीव भाव रक्त जीवनम जितेन्द्रियं जिताहवं जितात्मदेव जोषणम अनात्म भाव जित्वरम च जन्म मृत्यु जित्वरम अजेय कर्म भूपतिं पराजितं जयाजितं जितं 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 सुभावनो च भाव शून्य भाव विद्विभावनम भविष्य भाव भावकश्च भाव रूप भावक असंभवो न संभवो हि संभवो च संभव भवादृशो भवात् परो भवं हरो न संभवः। नितान्त नंदनं च नन्दिकेश्वरं नरं नरेश निर्मदं नरीमिरीह नायकं नरामरादिवन्द्यकं निजात्मनो निबोधकं नमामि चाभिनन्दनं च नातिवादनन्दकम्। ॐ नमो जिनाय ॐ नमो जिनाय ॐ नमो जिनाय ॐ नमो जिनाय। दरिद्र दर्प धर्ष धर्तृ धृष्ट धात्र तश्चितं धुरन्धरं धनिष्ठ धृत्व धृष्णु धूर्म संयुतं प्रशांत शुद्ध देह वाक्य चित्त चेतनायुतं सुबुद्धिदं च तं च तं च पंचकं च पंचमम्। सुपद्मनाथ पद्मनाभ पद्मदेव दैवतं सुपद्मबन्धु पद्मगन्ध पद्मपाणि पद्मदं सुपद्मवर्ण पाद पद्म पद्म पद्मलाञ्छनं परात्म पद्मतीर्थकं च पद्मवारवन्दनम्। सम्यक् अद्याभवत् सफलता नयनद्वयस्य देव त्वदीय चरणाम्बुजवीक्षणेन। अद्य त्रिलोक तिलक प्रतिभासते मे संसारवारिधिरयं चुलुक प्रमाणम्। अयि वार्तावली वीक्षकाः, सङ्गीतनिर्झरी क्रमात् पश्चात् कार्यक्रमस्य समापनकालः अस्ति साम्प्रतम् आपन्नः। कथं च अङ्कः एषः प्रातीयत इति भवन्तः दर्शकाः प्रतिस्पन्दनभूतवचांसि अस्मभ्यम् अत्र पट्टिकायां प्रदर्श्यमानसङ्केतेषु प्रेषयन्तु इति विनिवेदनम् अस्माकम्। तावत् अर्धहोरावधिकः कार्यक्रमः समापनीयः, अथ च अग्रिमाङ्कस्य आनयनं विधेयम् इति कृत्वा सानुमोदनं भावत्कं गन्तुकामाः अधुना वयं नमो नमः। महत्तरं महानुभाव मोक्षमार्ग मार्गिकं महार्णवं महन्त मङ्गलं महार्हमाठरं ममात्ममार्जनं महालयं मराल मार्मिकं नमोस्तु मन्त्रतो महामहात्मवीर शङ्करम्। पठेत्कृतं विशुद्धनन्दनेन शासकस्तुतिं भवेत् स्मरन् ध्रुवज्जनः सुकीर्ति बुद्धिशालिनं पुनश्च सो निजात्मभक्तिरञ्जितश्च नित्यशं समस्तकर्मणां विनश्च चादिवीर्वत् समस्तकर्मणां विनश्च चादिवीर्वत् समस्तकर्मणां विनश्च चादिवीर्वत् भवेत्।
पापा यहाँ से अपना प्लॉट शुरू होता है।